श्रीहरिद्रागणेशकवचम् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात्। ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः
हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात् ईश्वर उवाच शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात् अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि ॐ आमोदश्च शिरः पातु प्रमोदश्च शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूमध्ये च गणाधिपः गणाक्रीडो नेत्रयुगं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथश्च वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च ह्युदरे विघ्नहर्ता च लिङ्गके गजवक्त्रः कटीदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारूढः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं प्रपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुक्षयङ्करं ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात् धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैर्सदा आलापैर्यत्रायुर्व्ययतामियात् श्रीगणेशलक्ष्मीस्तोत्रम् नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः
चराचरमयायैव चराचरविवर्जित योगशान्तिप्रदात्रे ते सदा योगिस्वरूपिणे अनादये गणेशाय आदिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सदा ब्रह्मपतिं प्रभो अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवो भवत्। धन्यौ मे जनकौ नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा साश्रुयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा धनधान्यादिसम्भूतं सुखं विन्दति मानवः। नमो महाधरायैव नानालीलाधराय ते सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जित योगशान्तिप्रदात्रे ते सदा योगिस्वरूपिणे अनादये गणेशाय आदिमध्यान्तस्वरूपिणे आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते कर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन सदा शान्तिघनायैव
ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सदा ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवो भवत्। धन्यौ मे जनकौ नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। साश्रुयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं। दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। नमो महाधरायैव नानालीलाधराय ते। सदा स्वानन्दसंस्थाय भक्तिगम्याय वै नमः। अनन्ताननदेहाय ह्यनन्तविभवाय ते। अनन्तहस्तपादाय सदानन्दाय वै नमः। चराचरमयायैव चराचरविवर्जित। योगशान्तिप्रदात्रे ते सदा योगिस्वरूपिणे। अनादये गणेशाय आदिमध्यान्तस्वरूपिणे। आदिमध्यान्तहीनाय विघ्नेशाय नमो नमः। सर्वातिपूज्यकायैव सर्वपूज्याय ते नमः। सर्वेषां कारणायैव ज्येष्ठराजाय ते नमः। विनायकाय सर्वेषां नायकाय विशेषतः। ढुण्ढिराजाय हेरम्ब भक्तेशाय नमो नमः। सृष्टिकर्त्रे सृष्टिहर्त्रे पालकाय नमो नमः। त्रिभिर्हीनाय देवेश गुणेशाय नमो नमः। कर्मणां फलदात्रे च कर्मणां चालकाय ते। कर्माकर्मादिहीनाय लम्बोदर नमोऽस्तु ते। योगेशाय च योगिभ्यो योगदाय गजानन। सदा शान्तिघनायैव ब्रह्मभूताय ते नमः। किं स्तौमि गणनाथं त्वां सदा ब्रह्मपतिं प्रभो। अतश्च प्रणमामि त्वां तेन तुष्टो भव प्रभो। धन्याहं कृतकृत्याहं सफलो मे भवो भवत्। धन्यौ मे जनकौ नाथ यया दृष्टो गजाननः। एवं स्तुतवती सा तं भक्तियुक्तेन चेतसा। साश्रुयुक्ता बभूवाथ बाष्पकण्ठा युधिष्ठिर। तामुवाच गणाधीशो वरं वृणु यथेप्सितं। दास्यामि ते महालक्ष्मी भक्तिभावेन तोषितः। त्वया कृतं च मे स्तोत्रं भुक्तिमुक्तिप्रदं भवेत्। पठतां शृण्वतां देवी नानाकार्यकरं तथा। धनधान्यादिसम्भूतं सुखं विन्दति मानवः। श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं। कलाधरावतंसकं विलासिलोकरञ्जकम्।
अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपालदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मज मचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं नताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवक्त्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपालदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मज मचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं
नताशुभाशुनाशकं नमामि तं विनायकम् न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं नताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपालदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मज मचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहम् प्रगायति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। श्रीगणपत्यथर्वशीर्षम् हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपं
अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राडं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवचोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता।
ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राडं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात अवपुरस्तात् अवचोत्तरात्तात अवदक्षिणात्तात अवचोर्ध्वात्तात अवाधरात्तात सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः सुरोम गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं वरदं हस्तैर्बिभ्राडं मूषकध्वजम्
रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। इति श्रीगणपत्यथर्वशीर्षं सम्पूर्णम्।